ॐ अथ श्री रविग्रहपञ्चरत्नस्तोत्रम् जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्पपावघ्नं प्रणतोऽस्मि दिवाकरं सूर्यो अर्यमा भगस्त्वष्टा उषार्कस्सरितारविः गभस्तिमानजः कालो मृत्युर्दाता प्रभाकरः भूताश्रयो भूतपतिः सर्वलोकानमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः ब्रह्मस्वरूप उदये मध्याह्ने तु महेश्वरः अस्तकाले स्वयं विष्णु त्रयीमूर्तिदिवाकरः सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्माधरं देवं तं सूर्यं प्रणमाम्यहम् ॐ ग्रहराजाय विद्महे कालाधिपाय धीमहि तन्नो रविः प्रचोदयात् इति श्री रविग्रहपञ्चरत्नस्तोत्रम् सम्पूर्णम्।